श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांत रूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। आनोजने श्रवयदैवाना श्रुतं मे मित्रा वरुणा हवेमा इमा रुद्राय स्थिरधन्वने गिरः क्षिप्रेशवे देवाय स्वधाम्ने अषाढाय सहमानाय मीढुषे दिग्मायुधाय भरदा शृणोतन त्वादत्तेभिरुद्रशन्तमेभिः शतगोहिमा अशीय भेषजेभिः यस्मद्वेषो वितरम्यगोहः यमीवागश्चादय स्वाविशूचीः अर्हन् बिभर्षिमानस्तोगे आदे विधर्मरदागं सुम्नमेतो मानसौर्यस्य सन्दृशो युयोधाः अभिनो वीरो अर्वति क्षमेत प्रजाये महिरुद्र प्रजाभिः एवावभ्रावृषभजे गितान यथा देवनहर्नीशेन हगुंसि हावनश्रोर्णो रुद्रेह बोधि बृहद्वदेम विदधे सुवीराः परिणो रुद्रस्य हेतिस्तहि श्रुतम् मीढुष्टमार्हन् विभर्षि त्वमग्ने रुद्र आवो राजानम् सौर्यो देवी मुषसको रोचमानामर्यः नयोषामभ्येति पश्चात् यत्रा नरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रम् भद्रा अश्वा हरितः सूर्यस्य चित्रा एतद्वा अनुमाद्यासः नमस्यन्तो दिवः पृष्ठमस्थुः परिद्यावा पृथिवी यन्ति सद्यः तत्सूर्यस्य देवत्वं तन्महित्वम् मध्याकर्तोर्विदतको सञ्जुभार यदेतयुक्त हरितः सधस्थात् आद्रात्रिवासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुते द्योरुपस्थे अनन्तमन्यदृषदस्य वाजः कृष्णमन्यद्धरितः संभरन्ति अद्या देवा उदिता सूर्यस्य निरगोहसः पिबृतान् निरवद्यात् तन्नो मित्रो वरुणो मामहन्ताम् अदितिः सिन्धुः पृथिवी उदद्योः। ॐ